भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। नमस्ते गणपतये। त्वमेव प्रत्यक्षम् तत्त्वमसि, त्वमेव केवलम् कर्तासि, त्वमेव केवलम् धर्तासि, त्वमेव केवलम् हर्तासि, त्वमेव सर्वम् खल्विदम् ब्रह्मासि, त्वम् साक्षादात्मा।